ध्यानं सिन्दूरारुणमिन्दुकान्तिवदनं केयूरहारादिभिः दिव्यैराभरणैर्विभूषिततनुं स्वर्गादिसौख्यप्रदम् अम्भोजाभयशक्तिकुक्कुटधरं रक्ताङ्गरागोज्ज्वलं सुब्रह्मण्यमुपास्महे प्रणमतां सर्वार्थसिद्धिप्रदम् कवचं सुब्रह्मण्योग्रदः पादु सेनानी पादु पृष्ठदा गुहो मां दक्षिणे पादु वन्यजः पादु वामता शिरः पादु महासेन स्कन्दो रक्षे ललाटकं नेत्रे मे द्वादशाक्षश्च श्रोत्रे रक्षतु विश्वभृत् मुखं मे षण्मुखः पादु नासिकां शङ्करात्मज ओष्ठौ वल्लीपतिः पादु जिह्वां पादु षडानना देवसेनापतिर्दन्तान् चिबुकं बहुलोद्भवा कण्ठं तारकजित् पादु बाहु द्वादशबाहुक हस्तौ शक्तिधरः पादु वक्षपादु शरोद्भवा हृदयं वह्निभू पादु कुक्षिं पात्वम्बिकासुत नाभिं शम्भुसुत पादु कटिं पादु हरात्मज ऊरू पादु गजारूढो जानो मे जाह्नवीसुत जङ्गे विशाखो मे पादु पादौ मे शिखिवाहन सर्वाण्यङ्गानि भूदेश सर्वधातुंश्च पावके सन्ध्याकाले निशीथिन्यां दिवा प्रातर्जलेऽग्निषु दुर्गमे च महारण्ये राजद्वारे महाभये तुमुले रणमध्ये च सर्वदुष्टमृगादिषु चोरादिसात्वसे भेदे ज्वरादिव्याधिपीडने दुष्टग्रहादिपीतौ च दुर्निमित्तादिभीषणे अस्त्रशस्त्रनिपाते च पातु मां क्रौञ्चरन्ध्रकृत् यः सुब्रह्मण्यकवचम् इष्टसिद्धिप्रदं पठेत् तस्य तापत्रयं नास्ति सत्यं सत्यं वदाम्यहम् धर्मार्थी लभते धर्मम् अर्थार्थी चार्थमाप्नुयात् कामार्थी लभते कामं मोक्षार्थी मोक्षमाप्नुयात् यत्र यत्र जपेत् भक्त्या तत्र सन्निहितो गुहा पूजा प्रतिष्ठा काले च जपकाले पठेदिदं तेषामेव फलावाप्ति महापातकनाशनं यः पठेत् शृणुयात् भक्त्या नित्यं देवस्य सन्निधौ सर्वान् कामान्यः प्राप्य सोन्दे स्कन्दपुरं व्रजेत्।